स्वत्तं प्राहुरमव्यं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् गुणप्रवृद्धा विषयप्रवाला अधश्चा मूलानि संततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तदोपलभ्यते नातो नाचदीर्न च संप्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ते भूया त्वमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रसृता पुराणे निर्माणमोहाजितसङ्गदोषा आसान्यनित्या निवृत्तकाया दन्तैर्विमुक्ता सुखदङ्गसङ्गै गच्छन्त्यमूढा पदमव्ययं तत् न ते सूर्यो न शांशंको न पावका यद्गत्वा न निवर्तन्ते तद्धामा परमं मम ममैवांशो जीवलोके जीवभूता सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चा पुत्रामितैश्वरा गृहीत्वैतानि संयाति वायुर्गन्धानि वशात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनस्तायं विषयानुपसेवते उत्क्रामन्तं स्थितं वादि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्तात्मनं व्यवस्थितं यतन्तोऽप्यकृतात्मनो नैनं पश्यन्तात्मन्यासा यतं तेजो